जय श्री कृष्ण मैम। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अद्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परमोपेतास् ते मे युक्ततमां मतः। ये त्वक्षरमन्निर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचित्तन्यं च कूटस्थलमचलं ध्रुवम् सन्निमय्येयं नियङ्ग्रामं सर्वत्र समबुद्धयः ते प्राप्तवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्ति उपासते तेषामहं समुद्धतं मृत्युसंसारसागरात् भवामि न चितात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं संशयः। अत चित्तं समुद्धतं न शक्नोषि मयि स्थिरम् अभ्यासे योगिना ततो मामिच्छाप्तुं धनञ्जयम् अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अदैतदप्यशक्तोऽसि कर्तुं मद्यगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानं ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्तिनिरन्तरम् अद्वेष्ट सर्वभूतानां मैत्रः करुण एव च निर्ममो निरङ्कारः समदुःखः सुखं क्षमी सन्तुष्टो सततं योगी यतात्मा दृढनिश्चयः मय्यार्पितमनो बुद्धिर् ये मद्भक्तः स मे प्रियः यस्मिन्नो